ओम श्री गणपति अथर्वशीर्ष श्री गणेशाय नमः। ओम नमस्ते गणपते, त्वमेव प्रत्यक्षं तत्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वमा अववक्तारं अवश्रोतारं अवदातारं अवधातारं अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरार्तात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरात्तात् सर्वतोमा पाहि पाहि समन्तात्। त्वं वाग्मयसत्त्वं चिन्मयः, त्वमानन्दमयसत्त्वं ब्रह्मयः, त्वं सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्तो जायते, सर्वजगदिदं तत्तस्तिष्ठति, सर्वजगदिदं त्वयि लयमिष्यति, त्वं सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थित्योऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमासत्वं ब्रह्मभूर्भुवस्वरं। गडादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धिन्दूलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहितासन्धिः शेषा गणेशविद्या गणकऋषि निःशृगायत्रीछन्दं गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विघ्नहे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्चतं आविर्भूतं च सृष्टदो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनावरः। नमो व्रातपतये, नमो गणपतये, नमो प्रथमपतये। नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षयोधीयते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्निबाध्यते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुजानो अपापो भवति सर्वत्र धियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहाद्यासति स पापीया न भवति सहस्रवर्तनात् ययं काममधीते ततमन्येन साधयेत् अनेन गणपतिमीभिषिञ्चति स वाग्मी भवति चतुर्था मनश्न न जप्ति स विद्यावान् भवति। इत्यथर्ववर्णवाक्यं ब्रह्माद्यावर्णं विद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुर्यर्जति स वैश्रवणोपमो भवति यो लार्जयर्जति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमीर्भिर्जति स सर्वलप्ते स सर्वलप्ते अष्टो ब्राह्मान् साम्यग्राह्य हित्वा सूर्यवर्चस्वी भवति सूर्यगृहे महानद्या प्रतिमा सन्निधो वाज्वक्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद उत्युपनिषद। ॐ शान्ति शान्ति।